अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। स्वस्थ नारी सशक्त परिवार इत्याख्यस्य अथ अष्टम राष्ट्रिय पोषण मासस्य प्रधानमंत्री नरेंद्र मोदी अद्य मध्यप्रदेशे कुर्यात् शुभारम्भम्। धार जनपदे असौ प्रधानमंत्री मित्रोद्यानस्य स्थापयेत् आधारशिलाम्। प्रधानमन्त्रिणः नरेंद्र मोदिनः 75तमे जन्मदिवसावसरे भाजपेति दलम् अद्य प्रभृति समाचरेत् सेवा पखवाड़ा इति पक्षविशेषम्। सहस्रसंख्याकेषु जनपदेषु रक्तदानशिबिराभियानेन सह विभिन्नकार्यक्रमाणां भवेत् शुभारम्भः। प्रधानमन्त्रिणः जन्मदिवसावसरे विशिष्टः नेतारः प्रकाशितवन्तः शुभकामना सन्देशान्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ दूरभाषीय वार्तायां प्रदत्तवान् शुभकामनाः। ट्रम्प इत्यसौ उक्तवान् उत्कृष्टं कार्यं करोति प्रधानमन्त्री मोदी। इस्राएल देशेन गाजा क्षेत्रे विस्फोटकाक्रमणानि आरब्धानि। इस्राएल देशेन कथितं गाजा नगरं ज्वलत् अस्ति। वर्षद्वयस्य संघर्षे सर्वथा भीषणं विस्फोटाक्रमणमेतत्। आईसीसी महिला वनडे बैटिंग रैंकिंग इत्येतस्यां सूच्यां भारतस्य कीर्तिमानं। स्मृति मन्धाना इत्येषा पुनः विश्वस्य उत्कृष्टा क्रीडिका संवृत्ता। इंग्लैंड दलस्य नेट साइबर ब्रंट इत्येतां पराजितवती असौ। अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री मोदी अद्य स्वीये 75तमे दिवसावसरे मध्यप्रदेशस्य प्रवासं कुर्यात्। तावदद्य मध्यप्रदेशाय प्रधानमंत्री मित्रोद्यानरूपमुपायनम् असौ प्रदद्यात्। देशे निर्मास्यमाणेषु 7 प्रधानमन्त्रिमित्रोद्यानेषु एतत् प्रथमम् उद्यानं भवेत्। शीघ्रमेव तत्र कार्यारम्भः स्यात्। एतस्य उद्यानविशेषस्य निर्माणेन कार्पासोत्पादकानां कृषकाणां जीवने निर्णायकपरिवर्तनं सम्भवेत्। तत्रैव धार इत्यत्र प्रधानमंत्री मोदी महिलाकल्याणेन सम्बद्धानां विविधपरियोजनानां शुभारम्भम् अपि कुर्यात्। सहैव स्वस्थ नारी सशक्त परिवार अष्टम राष्ट्रिय पोषण मास इत्येतयोः अभियानयोः अपि शुभारम्भः तत्र भवेत्। अभियानस्य अन्तर्गतम् अद्यारभ्य अक्टोबर् मासस्य 2 दिनाङ्कं यावत् देशस्य सर्वेषु प्राशासनिकेषु स्वास्थ्यकेन्द्रेषु प्रतिदिनं स्वास्थ्यशिबिराणि आयोजितानि भवेयुः इति। प्रधानमन्त्रिणः नरेंद्र मोदिनः अद्य जन्मदिनमस्ति। अथ च एतस्मिन् विशिष्टे दिने भाजपेति दलं समग्र देशे सेवापक्षस्य आचरणं समारभेत। अद्य प्रभृति अक्टोबर् मासस्य 2 दिनाङ्कं यावत् सेवापक्षस्य आयोजनं भविष्यति। एतस्मिन् अवधौ उत्कृष्टानां विभिन्नकार्यक्रमाणाम् आयोजनं भविष्यति, येषाम् उद्देश्यं सामान्यजनान् यावत् सहायताप्रापणमस्ति। एतस्मिन् पक्षे रक्तदानशिबिराणि, स्वास्थ्यशिबिराणि, स्वच्छताभियानं, वृक्षारोपणं, संवादकार्यक्रमाः च आयोजिताः भविष्यन्ति। देशस्य प्रत्येकस्मिन् जनपदे एतेषां कार्यक्रमाणाम् आयोजनपराः सज्जताः कृताः सन्ति। सहैव प्रधानमन्त्रिणः मोदिनः राजनीतिकयात्रां निदर्शयन्ती विशिष्टा प्रदर्शनी अपि आयोजिता भवेत्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणे नरेंद्र मोदिने दूरभाषं कृत्वा तदीयं 75तमं जन्मदिवसम् उपलक्ष्य तस्मै शुभकामनाः प्रदत्तवान्। राष्ट्रपतिः ट्रम्प इत्येषः सामाजिके सञ्जालपटले उक्तसूचनां प्रकाशितवान्। असौ तत्र लिखितवान् यत् निजमित्रेण प्रधानमन्त्रिणा नरेंद्र मोदिना समं दूरभाषीय अद्भुतं संवादं कृतवान्। अहं तस्मै जन्मदिनस्य हार्दिकशुभकामनाः प्रदत्तवान्। असौ सुष्ठु कार्याणि कुर्वन् अस्ति। राष्ट्रपतिः ट्रम्प इत्येषः रशिया यूक्रेन मध्ये युद्धावसानं कर्तुं समर्थनाय प्रधानमन्त्रिणे नरेंद्र मोदिने धन्यवादमपि प्रदत्तवान्। तत्रैव प्रधानमंत्री नरेंद्र मोदी सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् मम 75तमे जन्मदिवसावसरे दूरभाषार्थं मह्यं शुभकामनाः च प्रदातुं धन्यवादः। मम मित्रं राष्ट्रपतिः ट्रम्प इत्येषः
भवतः समानमेव अहमपि भारतस्य संयुक्तराज्यामेरिकादेशस्य च मध्ये व्यापक वैश्विक सहभागितां नवोत्कर्षतां प्रति नेतुं सर्वात्मना प्रतिबद्धः अस्मि। वयं यूक्रेन देशस्य संघर्षस्य शान्तिपूर्ण समाधान दिशि भवतः उपक्रमस्य समर्थनं कुर्मः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः जन्मदिवसावसरे मान्यजनानां शुभकामना सन्देशाः आप्यमानाः सन्ति। एतस्मिन्नेव क्रमे वाराणसीस्थितस्य कैलासमठस्य महामण्डलेश्वरः आशुतोषानन्दगिरिवर्यः संस्कृतभाषायां स्वकं शुभकामना सन्देशं प्रधानमन्त्रिणं प्रति प्रेषितवान्। जन्मदिनस्य शुभाशयाः। भारतस्य यशस्विनः प्रधानमन्त्रीवर्यः भवते अभिनन्दनानि। राजर्षि परीक्षित द्वापरस्य अन्ते राजा आसीत्, कलियुगस्य प्रथमः राजा आसीत्। तदनन्तरं कोऽपि धर्मात्मा राजा न लभ्यते अधुना पर्यन्तं, किन्तु भवता तथा कृतं स्थापितं च 70+ धारायाः निर्वासनेन किंच श्रीराम मंदिर प्राण प्रतिष्ठापनेन अयोध्या विश्वस्य सनातन प्रेमिणः केन्द्रं संजातम् अस्ति। अधुना सर्वेषां हिंदू हृदयानां भवान् हृदय कमल इति व्याख्यायते ख्यायते। अतः भवते भूरि भूरि अभिनन्दनानि। प्रधानमंत्री नरेंद्र मोदी डेन्मार्क देशस्य प्रधानमन्त्रिणा मेटे फ्रेडरिक्सन इत्येतेन समं दूरभाषिकं संवादं समाचर्य भारत डेन्मार्क ग्रीन स्ट्रेटेजिक पार्टनरशिप इत्येतं सम्बन्धम् इतोपि सुदृढीकर्तुं प्रतिबद्धतां पुनरुदीरितवान्। एतदनु व्यापार निवेश नवाचारोर्जा जलप्रबन्धन खाद्य प्रसंस्करण सतत विकास सन्निभेषु क्षेत्रेषु सहयोगे बलम् असौ प्रदत्तवान्। वार्तावधौ प्रधानमंत्री मोदी संयुक्त राष्ट्र सुरक्षा परिषदि अस्थायी सदस्यतायाः सफलताम् अभिलक्ष्य डेन्मार्क इत्येतस्मै देशाय शुभकामनाः प्रदत्तवान्। सहैव प्रधानमंत्री यूक्रेन संघर्षस्य शान्तिपूर्ण समाधानाय भारतस्य समर्थनं पुनः उदीरितवान्। प्रधानमंत्री नरेंद्र मोदी डेन्मार्क देशस्य प्रधानमन्त्रिणा समं वार्तायाः सूचनां सामाजिके सञ्जालपटले एक्स इत्यत्र प्रकाशितवान्। असौ तत्र लिखितवान्, डेन्मार्क देशस्य प्रधानमन्त्रिणा मेटे फ्रेडरिक्सन इत्येतेन समं सुष्ठु संवादः समाचरितः। अवाभ्यां स्वीयां हरित रणनीतिकसहभागितां दृढयितुम् अथ भारत यूरोपीय संघ मुक्त व्यापार संधिं शीघ्रमेव प्रपूरयितुं दृढा प्रतिबद्धता प्रकाशिता। यूरोपीय संघ परिषदि अध्यक्षतायै डेन्मार्क देशस्य प्रधानमन्त्रिणे शुभकामनाः अपि अहं प्रदत्तवान्। यूक्रेन संघर्षस्य शीघ्रम् अवसानम् अभिलक्ष्य आवाभ्यां समन्वित रुचि विषये अपि चर्चा समाचरिता। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य सेवा पखवाड़ा इत्येतस्य अंतर्गतं दिल्लीवासिभ्यः 1600 कोटि रूप्यकस्य विभिन्नानां विकासपरियोजनानाम् उपहारं प्रदद्यात्। अत्रावसरे असौ एकाधिकैकशतम् आयुष्मान आरोग्यमन्दिराणि जनतायै समर्पयेत्। सममेव 5 चिकित्सालयेषु नवपरिसराणामपि लोकार्पणं कुर्यात् गृहमन्त्री अमित शाहः। अत्र दिव्यांगछात्रेभ्यः आवासालयसन्निभानाम् अनेकेषां विकासकार्याणां लोकार्पणम् अथ शिलान्यासः समाविष्टः अस्ति। एषः कार्यक्रमः दिल्लीस्थिते त्यागराज प्राङ्गणे मध्याह्नानन्तरम् आयोजितः स्यात्। संस्कृत क्षेत्रे प्रसिद्धं संस्कृत भारती इत्याख्यं संघटनं यथा समयं संस्कृत संबद्धान् विविध कार्यक्रमान् आयोजयति। स्वकार्यकर्तॄणां विकासाय च प्रतिवर्षं क्षेत्रानुसारं प्रान्तानुसारं च अभ्यासवर्गान् आयोजयति एतत् संघटनम्। एतस्मिन्नेव क्रमे 3 दिवसीयः उत्तरक्षेत्रस्य कार्यकर्तृविकासवर्गः कुरुक्षेत्रे आयोजितं गतः, यत्र उत्तरक्षेत्रवर्तिनां 5 प्रान्तानां शताधिकाः दायित्ववन्तः कार्यकर्तारः समुपस्थिताः अभवन्। तत्रैव अभ्यासवर्गस्य अन्तिमे दिने नागरिकसंवादगोष्ठ्याः अपि आयोजनं संस्कृतभारत्याः हरियाणाप्रान्तपक्षतः अभवत्। संस्कृतभारत्याः हरियाणाप्रान्तस्य सहमन्त्री भूपेन्द्र शर्मा संसूचितवान् यत् कुरुक्षेत्रस्य प्रबुद्धेषु संस्कृतसम्बद्धानां
विविधविषयाणां प्रतिपादनार्थम् एतस्याः नागरिकसंवादपरायाः संगोष्ठ्याः आयोजनम् अभवत्। क्षेत्र के आम जो सामान्य जन हैं, अनेक विषयों के जो बुद्धिजीवी लोग हैं, जो संस्कृत नहीं जानते, उन लोगों को संस्कृत भारती के बारे में या जो जिज्ञासाएं हैं वो बताने के लिए उन्होंने एक गोष्ठी का आह्वान किया, नागरिक गोष्ठी। तो उसमें शहर के बड़े प्रतिष्ठित लोगों ने, लगभग 150 लोगों ने भाग लिया और उसमें श्री देव पुजारी जी ने भारतीय ज्ञान परंपरा की संवाहिका संस्कृत कैसे हो सकती है, हमारे प्राचीन ज्ञान को जोड़ने के लिए संस्कृत कैसे पुल का काम कर सकती है, सेतु का काम कर सकती है, इस विषय पर एक बड़ी सार्थक चर्चा हुई। विद्याभारत्याः संस्कृतशिक्षासंस्थाने आयोजितायाम् एतस्यां नागरिकगोष्ठ्यां संस्कृतभारत्याः अखिलभारतीयसम्पर्कप्रमुखः श्रीशदेवपुजारी मुख्यवक्तृत्वेन उपस्थितः जातः। असौ तत्र देशस्य सम्पर्कभाषात्वेन संस्कृतस्य महत्तां विज्ञापितवान्। पूरे भारत के सभी राज्यों को स्वीकार्य भाषा केवल संस्कृत ही बचती है। जो भाषा प्रादेशिक भाषा नहीं है, किसी एक प्रदेश विशेष की नहीं है, पूरे भारत के सभी प्रांतों में जिसकी स्वीकार्यता है, समाज में संस्कृत की स्वीकार्यता है और इसलिए संस्कृत भारती का काम भी अच्छा है। उत्तराखंड राज्ये अतिवृष्टिकारणेन देवप्रयागस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रघुनाथकीर्ति परिसरस्य सम्पर्कमार्गः नगराच्छिन्नः जातः। सम्पर्कराहित्ये खाद्यादिवस्तूनां यानानि तत्र न प्राप्यमाणानि आसन्। अतिवृष्ट्या मार्गावरोधः कारणेन एषा समस्या तत्र उत्पन्ना। तावत् केन्द्रीय विश्वविद्यालयस्य छात्राः परिसरस्य समीपे यथायोग्यं मार्गपरिष्करणं कुर्वन्तः सन्ति। इस्राएल देशेन गाजा क्षेत्रे विस्फोटकाक्रमणानि आरब्धानि। तावत् इस्राएल देशस्य रक्षामन्त्रिणा कथितं यत् गाजा नगरं ज्वलत् अस्ति। एतत् वर्षद्वयस्य संघर्षे सर्वथा भीषणं विस्फोटाक्रमणम् अस्ति इति। आईसीसी महिला वनडे बैटिंग रैंकिंग इत्येतस्यां सूच्यां भारतेन कीर्तिमानम् अर्जितम्। स्मृति मन्धाना इत्येषा पुनः विश्वस्य उत्कृष्टा क्रीडिका संवृत्ता जाता। तावत् असौ इंग्लैंड दलस्य नेट साइवर ब्रंट इत्येतां पराजितवती। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।